ോവിന്ദമോദരമാധവീതിയ കമബിളമംഗളാചാര്യ വിരചിത ശ്രീഗോവിന്ദമോദരമാധവീതി ശ്രീഗുരുഭ്യോ നമ ഹരി ഓ അഗ്രൂ അഥ പാണ്ഡവാന दुःशासनेनाहृतवस्त्रकेषु कृष्णा तदाक्रोश अनन्यनाथ गोविन्द दामोदरमाधवेति श्रीकृष्णविष्णो मधुकैठवारे भक्तानुकम्पन् भगवन्मुरारे त्रायस्वमान् केशवलोकनाथ विक्रेतुकामा किलगोपकन्यां मुरारिपादार्पितचित्तवृत्तिः मध्यादिकं महावशात् अवोचत् गोविन्ददामोदरमाधवेतिवद तण्डुलाश्च संवर्पयन्तौ मुसलैर्प्रमुदा गायन्तीप्यो जनितानुरागा गोविन्ददा काचित्कराम्बोजपुटे निषण्णं क्रीडाशुकं किं शुकरत्ततुण्डम् అధ్యాపక్షేవిందోవీ గృహే గృహే గోపవధుస్సమూహ ప్రతిక్షణం పింజరసారిక స్ఖలద గిరం వాచయం గోవిందదామోదర గోవిందామోదరమాధవీతి पर्यङ्के काभाजम् अलं कुमारं प्रस्वापयन्तो लघोपकन्या जगुः प्रबन्धस्वरतालबन्धं गोविन्ददामोदर माधवेकी रामानुजं वीक्ष्णकेरिलोलगोपीन् गृहीत्वा नवनीतगोलम् आबालकं बालकम् आजुवा माधवेति विचित्रवर्णावर्णाभिरामे वेदो वक्राम्बुजराजांसे सदा मदीये रसनैग्रहरं हे गोविन्ददामोदर माधवीति अङ्कातिरूढं शिशुगोपरूढं स्तनं धयन्तं कमलैककान्तं सम्बोधयामा समुदायशोदा गोविन्ददामोदरमाधवी क्रीडन्तम् अन्तरमज्वत्मनं स्वं समं वयस्वै पशुपालपालै णाय प्रजुहाय कृष्णं गोविन्ददामोदर माधवेति यशोदयाकारमुल्लेखनेन गोकण्ठपाशेन निबद्धमान् रुरोधमन्दन् नवनीतभोजि गोविन्ददामोदर निजाङ्गणेकङ्गणके लौलं गोपी गृहीत्वा नवनीतगोलम् आमर्दयत्पाणितलेन नेत्रे गोविन्ददामोदर गृहे गृहे गोपवधोः कदम्बाः सर्वे मिलित्वा समवाययूग पुण्यानि नामानि पठन्ति नित्यं गोविन्ददामोदर माधवेति मन्दारमूले वदनाभिरामं बिम्बादरे पूरितवेणुनाथं गोगोपगोपीजनमध्यसंस्थं गोविन्ददामोदर माधवेति उत्थाय गोप्योपररात्रभोगे स्मृत्वा यशोदा सुतबालकेलम् गायन्ति प्रोच्ये दधिमन्तयन्त्यौ गोविन्ददामोदर माधवीति जग्नोदत्तो नवनीतपिण्डो गृहे यशोदा विचिक्षितन्ति उवाच सत्यं वदने म्रारे गोविन्ददामोदर माधवेति अभ्यर्चगेऽहं युवति प्रबुद्ध प्रेमप्रवाहादि निर्मयन्था गायन्ति गोप्यूथसखि समेता दामोदर माधवीति क्वचित् प्रभाते दधि पूर्णपात्रे निक्षिप्यमन्तः युवतिः मुकुन्दम् आलोक्यगानं विविधं करोति गोविन्द क्रीडापरं भोजनमजनार्थं हितैष्णे स्त्री तनुजं यशोदा आजुयुवद खलाखी गोविंद दामोदर माधवीति सुखम शयानम निलये च विष्णुं दीर्घर्षि मुख्य मनय प्रपन्न तेनाचितो तन्मयतां रजिन्ती गोविंद दामोदर माधवीति विहाय निद्रां अरुणोदये च विहाय कृत्यान जीव मुख्याः वेदावसाने प्रपन्ति नित्यं गोविन्ददामोदर माधवीति वृन्दावने गोपगणाश्च गोप्यो विलोक्य गोविन्द गोविन्दवियोगखिन्नां राधां जगः साश्वविलोचनाभ्यां गोविन्ददामोदर माधवी प्रभातसञ्चारगतानुगावास्तद्रक्षणार्थं दनयं यशोदां प्राबोधयत्प्राणितलेन मन्दः गोविन्ददामोदरमाधवीति क्रमशः